विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचां पद्मालयां पद्मां सुचिं स्वाहां सदां सुदां धन्यां हिरण्मयीं लक्ष्मीं दिग्गपुच्छां विदावरे अदितिं च दिग्दीप्तां वसुधां वसुधारिणीं नमामि कमलाकान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपदां बुद्धिं अनगां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियरमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलाम् आलादजननीं पुष्टिं शिवाश्रयोगरीं सतीं विमलां विश्वजन